पंडितजींना मी विनंती करतो की आपण आपल्या सत्काराला उत्तर द्यावं. नमस्ते शारदे देवी काश्मीर प्रवासिनी त्वाम अहम प्रार्थये नित्यं विद्यां बुद्धिंच देहि मे. सदाशिव समारंभां शंकराचार्य मध्यमां भारती तीर्थपर्यंतां वंदे गुरुपरंपरां. नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमः. अयि मान्याः, मया मदीये जीवने गतानि 61 वर्षाणि यदा सर्वप्रथमं नरेंद्र मोदी महोदयानां राज्ये विद्यमानस्य सोरटी सोमनाथस्य प्राणप्रतिष्ठा प्रथमदिने डॉक्टर राजेंद्र प्रसादानां साक्षित्वेन वदिष्यामि चेत् संस्कृतं, लिखिष्यामि चेत् संस्कृतं, चिन्तनं करिष्यामि चेत् संस्कृतं, कलहः वा भवतु प्रेम वा भवतु स्वप्नदर्शनमपि संस्कृतम् इति सा प्रतिज्ञा आसीत्. अद्य यावत् भगवता यत् आयुः मह्यं दत्तं सा प्रतिज्ञा मया अद्य यावत् परिपालिता. इतः परं यदि आयुः तत्र किमपि अवशिष्टं भवति नरेंद्र मोदी महोदयानां प्रार्थये न विष्णुः पृथ्वीपति प्रातिमवचनम्. अस्माकं पुरुषोत्तमः नरेन्द्रः पुरुषेन्द्रः यदि शासकः विद्यते, मम एका प्रार्थना विद्यते, शिशुशालातः आरभ्य संस्कृतं न भाषात्वेन संस्कारत्वेन अभ्यासयन्तु. कति भाषा शिक्षणम्, एकभाषा द्विभाषा सूत्रं त्रिभाषा सूत्रं. संस्कृतं केवलं भाषा नास्ति, संस्कृतम् एव संस्कृतिः, संस्कृतम् एव संस्कारः. अतः भाषा गणनाम् अकृत्वा संस्कृतं शिशुशालातः आरभ्य अन्तिमपर्यन्तं विश्वविद्यालयपर्यन्तं संस्कारत्वेन यदि पाठितं भवेत् तर्हि यत् स्वप्नचित्रं डॉक्टर भट्कराणां सर्वेषाञ्च जगद्गुरुपदं लभेत भारतवर्षं संस्कृतं विना तत् नैव शक्यप्रायम्. उत्तराचलशासनेन संस्कृतभाषा राजभाषात्वेन स्वीकृता विद्यते. अहं प्रार्थये नरेंद्र मोदी महोदयः आगामिनि निर्वाचने इतोप्यधिकेन आधिक्येन निर्वाचिताः सन्तु. सर्वप्रथमं गुर्जर राज्ये संस्कृतभाषा राजभाषा भवद्भिः उद्घोषणीया, तथा इतरैः अनुकरणं करणीयं भवेत्. अत्र उपकारः संस्कृतविषये नास्ति. भारतशासनेन एकरूप्यकमुद्रापत्रं भवतु, सहस्ररूप्यकमुद्रापत्रं भवतु, 1000 रूप्यकाणि इति तत्र अङ्गीकृतं. शासनेन लक्ष्मीपूजनं कृतं. सर्वासु धनपत्रिकासु तेन संस्कृतम् उल्लिख्य नरेंद्र मोदी महोदयः न प्रौढानां कृते न केवलं वृद्धानां कृते शैशवात् आरभ्य रघुवंशस्य कालिदासीयं वचनं शैशवेभ्यश्च विद्यानां सा विद्या संस्कृताश्रिता. अतः सत्वरातिसत्वरम् उत्तराञ्चलवत् गुर्जरराज्ये यदि राजभाषा संस्कृतं भवेत् महाराष्ट्रशासनस्य कदाचित् सुबुद्धिः भवेत्. नरेंद्र मोदी आगे गच्छतु, इतराणि राज्याणि तत्पश्चात् गच्छन्तु. यद्यत् नरेंद्र मोदी अद्य करोति गुर्जरशासने, गते सप्ताहे महाराष्ट्र टाइम्स् सकाळपत्रे लेखद्वयम् आगतम्. अत्रत्याः उद्यमशीलाः तत्र गताः आसन्. तैः उक्तं गुर्जरराज्यस्य अनुकरणम् अस्माभिः कर्तव्यम्. अतः संस्कृतविषये अपि नरेन्द्रेण पुरुषोत्तमेन यदि शिशुशालातः संस्कृतम् आरब्धम्, अमृतवाणी संस्कृतभाषा नैव क्लिष्टा न च कठिना इति मया अर्धशतवर्षपूर्वम् एका कविता लिखिता. कर्नाटकराज्यशासनेन 9वी कक्षायां पाठिता. लक्षशः कर्नाटकजनाः तां कवितां पठन्ति. अधुना महाराष्ट्रशासनस्य मुजुमदार महोदयः सद्बुद्धिः सञ्जाता. अस्मात् आरभ्य महाराष्ट्रशासने अपि 9वी कक्षा कृते नैव क्लिष्टा न च कठिना पाठयिष्यते. गुर्जरराज्ये अपि अनुकरणं भवतु. भारतवर्षे सर्वत्र संस्कृतं सरलभाषा, अमृतभाषा, संस्कारभाषा, संस्कृतिभाषा, भारतस्य भाषा
इति कृत्वा तस्याः नाम भारती। अतः यदि सर्वत्र संस्कृतं भवेत् मदीयम् आयुः कदाचित् शतवर्षं पर्यन्तं यदि स्यात् तर्हि अहं द्रष्टुमिच्छामि यावत् अन्तिमश्वासपर्यन्तं संस्कृतं विना मया अन्यत् किमपि न कर्तव्यं। तदर्थं नरेन्द्रमोदी महोदयैः आश्वासनं दत्तव्यं न केवलं प्रतिगृहं संस्कृतम् एतेषां संस्कृत एजुकेशन् टु एव्री होम् ETH संस्था विद्यते। मया प्रक्षते किमिति एव्री होम् एव्री हार्ट इट् मस्ट गो। संस्कृतं प्रति हृदयं न प्रतिभवनं प्रति हृदयं संस्कृतं प्राप्नोतु एतावती मदीया इच्छा विद्यते। नरेन्द्रमोदी आश्वासनं भगवतः विष्णोः वरदानं भवेत् इति प्रार्थये। राजेंद्र प्रसाद चरितात् आरभ्य मया डॉक्टर अम्बेडकराणां भीमायनपर्यन्तं योऽयं प्रवासः कृतः अग्रे कदाचित् नरेन्द्रचरितमपि नरेन्द्रायणं मया लिखितव्यं भवेत्। एतादृशं सर्वोत्कृष्टम् आदर्शं सर्वोत्तमं शासनं नरेन्द्रमोदी महोदयानां भवतु। अस्माकं सर्वेषां या आशा विद्यते प्राकट्येन न मया उच्यते सर्वेषां हृदये विद्यते सर्वोच्चस्थानं स्वतन्त्रस्य रामराज्यस्य मोदी हस्तेन सर्वेषां साक्षात्कृतं भवतु इति भगवन्तं प्रार्थ्य विरमामि। नमो नमः।